विद्याधिने नमः अन्नानां वदने नमः नमो हरिकेशाय नमः भवेदिने नमः पुष्टानां वदने नमः नमो भवस्यकेत्यै नमः जगदां वदने नमः नमो रुद्राय नमः आददाविने नमः कक्षानां वदने नमः नमो भवन्दने नमः वारिवस्कृताय नमः भोजनेधां वदने नमः नमो वच्छेद्घोषाय नमः आकन्दजने नमः नीलां वदने नमः नमः कृष्णवेदाय नमः धामने नमः सस्वनां वदने नमः नमः स्वगमानाय नमः निव्यादिने नमः आं नमः नमो निजनवे नमः परिजनाय नमः अरण्यानां वदने नमः नमस्त्रगामिभ्यो नमः जगागम्भ्यो नमः शुल्लकेभ्यः नमः ओ नमः नमो नभ्यो नमः अरदेभ्यः नमः ओ नमः नमो नदेभ्यो नमः नरबलेभ्यः नमः ओ नमः नमस्तेनाभ्यो नमः सेनानिभ्यः नमः ओ नमः नमः क्षत्रेभ्यो नमः संग्रगेन्द्रभ्यः नमः ओ नमः नमः दक्षभ्यो नमः सकालेभ्यः नमः ओ नमः नमः कुलालेभ्यो नमः कर्मालेभ्यः नमः ओ नमः नमः पुञ्जिष्टेभ्यो नमः कुशालेभ्यः नमः ओ नमः नमः शकृभ्यो नमः धन्वकृभ्यः नमः ओ नमः नमो मृगयभ्यो नमः स्वनिभ्यः नमः वन्याय नमः वर्णसत्याय नमः नमो मकरमाणाय नमः भिन्नने नमः नमः आख्यदने नमः प्रख्यदने नमः नमो भो नमः गिरिगेभ्यो नमः देवानागं गृदयेभ्यो नमः नमो विक्षीणकेभ्यो नमः नमो विजिह्वङ्केभ्यो नमः नमः आनिगृदेभ्यो नमः नमः आमीवन्तेभ्यो नमः रुद्रद्रसिद्धि नामार्चनं समर्पयामि तजेवं वेद यो भामायतनं वेद आयतनवान् भवति नमः शम्भवे नमो भवेद नमः शङ्कराय नमयस्कराय नमः शिवाय शिवधराय ईशानाघट्टिकाः विश्वनाथ परमेश्वराय नमो नमः नन्दिकेश्वराय नमो नमः वेदोक्ते मन्त्रपुष्पाञ्जलिं समर्पयामि ॐ अग्निमेनेले पुरोहितं यज्ञस्य देवमृत्युजं कोदाहारं तत्नदातामं हरिः ओं पठेत् वार्देत्ता वाजवन्त देवो वत्समिदा प्राप्यजदोद्रेष्टतमाजकर्मणे हरिः ओं अग्नाजादिरीतके गृणानो अभ्यदातके यहोदादन्ति बर्हिषे हरिः ओं शन्नो देवीर्भृत्तजावो भवन्तु वीतके संयोरमित्रे बन्धुराः हरिः ओं अदादो दुर्सपूर्णमासुभ्याहान्यास्यामः प्रातरग्निहोत्रं अग्नेर्वाददादि नगरज्योन्यमध्यं प्रणयति आद्यं वृणमीडानं द्रोहोदं पुरस्कृतं परमेकाक्षरं ब्रह्म व्यक्ताव्य अग्नेर्वाददादि नगरज्योन्यमध्यं प्रणयति आद्यं वृणमीडानं द्रोहोदं पुरस्कृतं परमेकाक्षरं ब्रह्म व्यक्ताव्य